ओम श्री दत्ताय गुरवे नमः। श्रीपाद श्री वल्लभाय श्री नरसिंह सरस्वत्यै नमो नमः। श्री शंकराचार्य विरचित श्री दत्ताष्टकम्। ब्रह्म श्रीशहरस्वरूपमचलं लिंगं जगद्व्यापकम् सत्त्वज्ञानमनन्तमक्षरामजम् चान्तर्बहिर्व्यापकम् स्वच्छन्दं सुगनाश्रितं सदमलं सर्वेश्वरं शाश्वतम् वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम् विश्वस्यायतनं विराटतनोऽवृतं वेदान्तसारं विदो चन्द्रादित्यकृशानुनेत्रमनघं ज्योतिपरं जीवनम् उत्पत्तिस्थितिनाशनं जगदिदं चैतन्यबीजात्मकम् वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम् शास्त्राकारमणिककाव्यरचना दीक्षोपमाङ्गीकृतम् कालातीतमनादिसिद्धपरमं कर्पूरगौरोपमम् निच्छीमं निगमादितं निधिपरं नेतीति निर्धारितम् वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम् भूतानामधिदैवतं निजमहातत्त्वं पुराणं परं मूलस्थाननिवासिनं मुनिवरं मृत्युञ्जयं मुक्तिपदं सर्वोपाधिविवर्जितं चातिशयैः सर्वेन्द्रियैः स्वादितम् वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम् आदिव्याधिहरं नृणामतिशयं चारोग्यमयोकरं सौभाग्यं सकलेप्सितार्थकरणं सम्पत्करं शोभनं कल्याणं कलिदुःखदोषशमनं कारुण्यपुण्येश्वरम् वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम् आनन्दानन्दकर्ता त्रिभुवनगुरुः शुद्धसत्त्वप्रधानम् अज्ञानां ज्ञानदाता गणयति शयनं शुद्धसत्त्वप्रकाशम् सोऽहं सर्वात्मत्वे जगदिखिलपदं पूर्णबोधं पुराणम् वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम् भक्तानामभयङ्करं भवभयक्लेशापहारं शुभं निर्विघ्नं निरुपद्रवं सुनियतं नित्योत्सवं निर्मलम् शत्रोस्तापसहरिणं लघुनतातापत्रयोन्मूलनम् वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम् सोऽहं हंसः स्वगतवरपरं पूर्णमानन्दसाक्षी व्योमाकारं विशालविभवप्रभवभूतमाद्यन्तसाक्षी ज्ञानं ज्ञानार्धसारम् अहमिह नियतम् अद्वितीयम् वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम् ओम श्री दत्ताय गुरवे नमः। श्रीपाद श्री वल्लभाय श्री नरसिंह सरस्वत्यै नमो नमः।